Is there anybody to chant, repeat anything today? Mahadev, can I chant 1 to 7? 1 to? 1 to 70. 70, okay. अथ पाणिनीय सूत्र पाठे चतुर्थाध्याये द्वितीय पाद तेन रक्तम रागात लाक्षारोचना शकल कर्दमाठक नक्षत्रेण युक्त काल लुभ विशेषे संज्ञायां श्रवणाश्वत्थाभ्याम द्वंद्वार्थः दृष्टं साम कलेर्ढक वामदेवाड्यड्यौ परिवृतोऽर्थः पाण्डुकम्बलादिनिः द्वैपवैयाघ्रादिन् कौमारापूर्ववचने तत्रोद्धृतममित्रेभ्यः स्थण्डिलाक्षयति तरिव्रते संस्कृतं भक्षाः शूलोखाद्यत तद्भ्रष्टक उदश्रितोऽन्यतरस्याम् श्रीराढ्यन्य सास्मिन् पौर्णमासीति संज्ञायाम् आग्रहायण्यश्वत्थाट्ठक विभाषा फाल्गुनी श्रावणा कार्तिकी चैत्रीभ्यः सास्य देवता कस्येत् शुक्राद्घन् अपोनप्त्रपान्नप्त्रभ्याङ्घः छच महेन्द्राध्वाणो च सोमाट्यन् वायव्रतपितृशसो यत् द्यावा पृथिवीषु नासीरमरुत्वदग्नीषोमवास्तोष्गृहमेधाच्छच अग्नेरढक कालेभ्यो भवत् महाराजप्रोष्ठपदाठ्य पितृव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्योन् गोत्रोक्षोष्ट्रोरभ्राजराजन्यराजपुत्रवत्समनुष्याजाद्वुञ् केदाराद्यञ्च ठैङ्कवचिनश्च ब्राह्मण माणव वाणवाद्यन् ग्रामजन बंधु सहायेभ्यस्तल् अनुदात्तादेरं खंडिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक केशाश्वाभ्यां यच्छावान्यतरस्यां पाशादिभ्यो यः खलगोरथात् नित्रकट्यचश्च विषये देशे राजन्यादिभ्यो भौरिक्याद्येषु कार्यादिभ्यो विधर्भक्तलौ सोऽस्यादिरिति छन्दसः प्रगाथेषु संग्रामे प्रयोजनयोद्धृभ्यः तदस्यां प्रहरणमिति क्रीडायां नः घ्नियस्यां क्रियेति ञः तदधीते तद्वेद क्रतूक्थादिसूत्रान्ताट्ठक रमादिभ्यो मुन् अनुब्राह्मणादिनिः वसन्तादिभ्यष्ठक प्रोक्ताल्लुक सूत्राच्चकोपधात् छन्दो ब्राह्मणानि च तद्विषयानि तदस्मिन्नस्तीति देशे तन्नाम्नि तेन निर्वृत्तं तस्य निवासः तावदेव महोदय. Sorry, Varun, can you repeat 54th sutra? Bhaurikya Deshu Karya Debhyo Vidhal. Please repeat. Bhaurikya Deshu Karya Debhyo Vidhal Bhaktalau. Okay, then can you repeat 48, Kesha Swabhyam. केशाश्वाभ्यां यच्छावान्यतरस्यां यच्छावा इज इट यच्छावा यच्छावान्यतरस्यां ओके वन्यतरस्यां दैट इज दैट ही हैज टोल्ड करेक्टली दैट यच्छावा ही इज टेलिंग दैट इज नॉट करेक्ट यस यच्छावान्यतरस्यां ओके दैट्स ऑल बरा I have something to tell. I have, sir. Now, four, two more adhyayas are left, eight padas are left. It will take maybe March, April, you told, but we are lagging behind in the exams. Still 18 padas are to be examined. It will overshoot that April. How we are planning? I have not yet planned. Okay. I will plan and direct you now. Okay. After Navaratri, I will plan and direct you now. Okay. Dhanyavaad. Anybody else for Parayanam? Ram, sir. Ah. Sorry. Okay. From 21 to 40, I will try to recite. Please, sir. Sasmin Purnamasiti Sangyayam. आग्रहायण्यश्वत्थाठक
विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रिभ्यः सास्य देवता तस्येत शुक्राधन अपोनप्त्रपानप्त्रिभ्यांगः छच महेन्द्राद्घानौ च सोमाट्यन वायुवृतुपृतुषसो यत् ध्यावा पृथिवीशुनासीरमरुत्वग्नि शोमवास्तोष्पतिग्रह मेधाच्छ च अग्निर्ढक कालेभ्यो भववत् महाराज प्रोष्टपदाठै पृथिव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्योन गोत्रोक्षोष्ट्रोरभ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्वि केदाराद्यञ्च ठक्ठैङ्कविनश्च ब्राह्मणमानववाडवाद्यन् ग्रामजनसहेभ्य बन्धुभ्यस्तल ग्रामजनबन्धुसह सह ओके ग्रामजनबन्धुसह ग्रामजनबन्धुसहायेभ्यस्तल् अनुदात्तो देवैः खण्डिकादिभ्यश्च चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक् केशाश्वाभ्यां यञ्छावन्यतरस्यां पाशादिभ्यो यः खलगोरथात् हिनित्रकट्यचश्च तावदेव महोदय अनुदात्ता देवैः Okay, very good. Then can we come to 32? Okay. Dhyava prithivi shunasira marutvagni shoma vastoshpati grahamedachacha. Shunasira marutvadagni shoma. Marutvadagni shoma. That part you are not clearly telling. Some hesitation. Okay. Marutvadagni. Marutvadagni shoma. Okay, I'll try once more. Dhyava prithivi shunasira marutvadagni. Yeah. Marutvadagni shoma vastoshpati graha medhachacha. Fantastic. Dhanyavada, that's all. Dhanyavada. तेन रक्तं रागात् लाक्षारोचना शकलकर्दमाट्ठके नक्षत्रेण युक्तः कालः लुभविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां द्वन्द्वाच्छः दृष्टं साम कलेर्ढक वामदेवाद्यद्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैपवैयाघ्राधे कौमारा पूर्ववचने तत्रोद्धृतममत्रेभ्यः स्थण्डिलाच्छैतरिप्रते संस्कृतं भक्षाः शूलोखाद्यत दघ्नष्ठक दघ्नष्ठक उदस्वितोऽन्यतरस्य दघ्न दध्न ओन्ली न दध्नष्ठक दध्नष्ठक उदस्वितोऽन्यतरस्यां क्षीराढ्यै सास्मिन् पौर्णमासीति There's a sanyayam also in book, it's not. Sasmin paurnamasiti sanyayam agrahayanyashvatyatthak vibhashka phalguni shravana kartiki chaitribhyah
सास्य देवता कस्ये शुक्राद्घन अपोनपत् अपोनपत्रपान नपोनपत्रपान घह अपोनपत्रपान त्रिभ्याम घह छच महेन्द्राद्घाणौ च सोमाट्यन् वायुवृतु पितृषसोत् द्यावा पृथ्वी सुनासीर मरुत्वदग्नी सोम वास्तोष्पति गृहमेधा छच अग्नेर्ढक कालेभ्यो भववत् महाराज प्रोष्ठपदार्थै पितृव्यमातुलमातामह पितामहाः तस्य समूहः भिक्षादिभ्योन् गोत्रोक्षोष्ट्रोरभ्रराजराजन्य राजपुत्र वत्स मनुष्याजाद्वै केदाराज्ञै च ठैकवच निश्चय उत्तमं नमो नमः सम्यक् उत्तमं धन्यवादाः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिन येनवः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः राम राम नमस्कारः।